ॐ नमो भगवते स्वर्णाकश्चन भैरवाय धनधान्यबुद्धिकराय शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा ॐ नमो भगवते स्वर्णा कश्चन भैरवाय धनधान्यबुद्धिकराय शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा ॐ नमो भगवते स्वर्णा कश्चन भैरवाय धनधान्यबुद्धिकराय शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा ॐ नमो भगवते स्वर्णा कश्चन भैरवाय धनधान्यबुद्धिकराय शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा ॐ नमो भगवते भैरवाय स्वर्णाकनभैरवाय धनधान्यवृद्धिकराय शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा ॐ नमो भगवते स्वर्णा कश्चनभैरवाय धनधान्यबुद्धिकराय शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा सर्ना कर्शन भैरवाया धन धान्य विद्य कराया शिवग्रम धनम धानम स्वनम देहि देहि वश्य वश्य कुरु कुरु स्वाहा उम् नमो भगवते सर्ना कर्शन भैरवाय धनधान्य धान्य विद्य कराया शिवग्रम धनम धानम स्वनम देहि देहि वश्य वश्य कुरु कुरु स्वाहा उम् नमो ते सार्ना कश्यन भैरवाय धनधान्य वृद्धि कराय शीघ्रं धनं धान्यं स्वर्णं देहि देहि वश्य वस्य कुरु कुरु स्वाहा ओम नमो भगवते सार्ना कश्यन भैरवाय धनधान्य वृद्धि कराय शीघ्रं धनं धान्यं स्वर्णं देहि देहि वश्य वस्य कुरु स्वाहा